पश्यन्ति सूरजः दिवीव चक्षुराततम् तद्विप्रासो विपन्यगोचारवां तस्समिन्धते आर्यत्परमं पदम् पर्याप्त्यानन्तरायाय सर्वस्तोमोदिरात्रोत्तमः भवति सर्वस्याप्ते सर्वस्य नित्ये सर्वजयति। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजोपशान्तये तदेव लग्नं सिद्धं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे नेङ्घ्रीगं प्रमेयत्रे योगेश्वरः कृष्णाय सर्वार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवान् आचम्या प्राणानायम्या हस्तं प्रक्षाल्य नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं चन्द्रकाय नमः ओं माधवाय नमः गौतमाय नमः दक्षिणाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे सर्वदेवानां धूपोऽयं प्रतिप्रभ्यतां धूपं आखलनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानां मुञ्चन्वागं हसः स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा नारिकेल खण्डानि ओम पुगीफल समायुक्तं नागमण्डलेन कर्पूर संयुक्तं ताम्बूलं प्रतिगच्छतां कर्पूर ताम्बूलं निवेदयामि समस्तोपचारा विष्णु परमं पदकं सदा पश्यन्ति सूरजः दिवीव चक्षुराततं तद्विप्रासोऽविते विचारयत् परमं पदम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुदेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनंद कर्पूर धारयामि येडुकोंडलवाड वेंकटरमण गोविंद गोविंद या पाम पुष्पं वेदा पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा पाम पुष्पं पुष्पवान् योक्तमन्त्र पुष्पाञ्जलिं समर्पयामि ओम वृषशैलाधिपयेव दैवतन्नः दैवतन्नः फणिशैलाधिपयेव दैवतन्नः श्री श्रीनिवास परमन्धनन्नः श्री श्रीनिवास भाग्यलक्ष्मी करताङ्गे सौम्यलक्ष्मीः त्वयतु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वचस्वमायुष्यमारोग्यमाविधाक्षोभाण्यं धनं वशं बहुपुत्रलाभं शतशं वत्सरं दीर्घमायुः पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति देवादे पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेमारुन्धे